दृश्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानां कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापिनं प्रतिदिनं कुरु मां मुकुन्द। जयतु जयतु देवो देवकीनन्दनोऽयम् जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथ्वी भारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम्। भावे भावे हृदयभवने भावयेयं भवन्तम्। नास्थाधर्मे नवसुनिचये नैव कामोपभोगे यद्भाव्यं तद्भवतु भगवन् पूर्वकर्मानुरूपम्। एतत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम्। अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। चिन्तयामि हरिमेव सन्ततं मन्दहासमुदिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। करचरणसरोजे कान्तिमन्येत्र श्रममुषि भुजवीचि व्याकुले गाधमार्गे हरिसरसि विगाह्यापीयतेजो जलौघम्। भवमरुपरिखिन्नः क्लेशमद्य त्यजामि। सरसि जनयने सशङ्खचक्रे मुरभिरिमाविरमस्व चित्तरन्तुम्। सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामीश्वरं यातना। नामीनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः। आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम्। लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः। भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां। विषमविषयतो ये मज्जतामप्लवानां
भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वम् सरसिजदृशि देवे तारकी भक्तिरेका नरकभितिनिषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्भूतमोहोर्मिमाले दारावर्ते तनयसहजग्राहसङ्घकुले च संसाराख्ये महति जलधौ मज्जतां न स्त्रिधामन् पादाम्बोजे वरद भवतो भक्तिनावं प्रयच्छ पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो लघु तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रारुद्रपितामहः प्रभृतयः कीटा समस्तासुरा दृष्टे यत्र स तारको विजयते श्रीपादधूलीकणः हे मर्त्याः परमं हितं शृणुत वो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थितः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुम् मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः नाथेनः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसाम् सेव्ये स्वस्य पदस्य दातरि परे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्राणेष्वमल्पार्थदम् सेवायै मृगयामहे नरमहो मूढावराकावयम् बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोत्कीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलाध्यानामृतस्वादिनाम् अस्माकं सरसीरुहाक्ष सततम् सम्पद्यतां जीवितम् यत्कृष्णप्रणिपातधूलिधवलं तद्वर्ष्म तद्वै शिरस् ते नेत्रे तमसोज्झिते सुरुचिरे याभ्यां हरिर्दृश्यते सा बुद्धिर्विमलेन्दुशङ्खधवला या माधवाध्यायिनी सा जिह्वामृतवर्षिणी प्रतिपदं या स्तौति नारायणम् जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथा श्रोत्रद्वयं त्वं शृणु कृष्णं लोकयनोचनद्वयहरेर्गच्छन्त्रयुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसी मूर्धन्नमाधोक्षजम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधयः सर्वं हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते
देवः स नारायणः मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयन कृशानुना कृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः आथे धातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नन्दने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत्प्रपञ्च जठरे विश्वेश्वरे श्रीधरे गोविन्दे कुरु चित्तिवृत्तिमचला मन्यैस्तु किं वर्तनैः माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातं मास्मार्षं माधवत्वम् अपि भुवनपते चेतसापन्भुवानान् मा भूवं त्वत्सपर्या अपरिकररहितो जन्म जन्मान्तरेऽपि मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्यभृत्यपरिचारकभृत्यभृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ तत्त्वं ब्रुवाणानि परं परस्तान् मधुक्षरन्तीव मुदा वहानि प्रवर्तय प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि नमामि नारायण नाम पंकजम् करोमि नारायण पूजनं सदा वदामि नारायण नाम निर्मलम् स्मरामि नारायण तत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्त प्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् भक्तापाय भुजङ्गकारुणमणिस्त्रैलोक्यरक्षामणिर् गोपीलोचन चातकाम्बुदमणि सौन्दर्यमुद्रामणि यः कान्तामणि रुक्मिणी घनकुचद्वन्द्वैकभूषामणि श्रेयो देवशिखामणिर्दिशतनो गोपालचूडामणि शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रम् समुचिततमसः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततं जन्मसाफल्यमन्त्रम् व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रार्तिकरौषधं त्रिजगतां सज्जीवनैकौषधम्
भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधं पिब मन श्रीकृष्ण दिव्यौषधम् कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणः प्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चेतश्चिन्तय कीर्तय स्वरसनेनम्रीभवत्वं शिरो हस्तावञ्जलिसम्पुटं रचयतं वन्दस्वदीर्घं वपुः आत्मन् संशयपुण्डरीकनयनं नागाचलेन्द्रस्थितम् धन्यं पुण्यतमं तदेव परमं दैवं हि संसिद्धये शृण्वन् जनार्दनकथा गुणकीर्तनानि देहेन यस्य पुलकोद्गमरोमराजीः नोत्पद्यते नयनयोर्विमलाम्बुमाला धिक्तस्य जीवितमहो पुरुषाधमस्य अन्धस्य मे हृतविवेकमहाधनस्य चौरैः प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य देवेश देहि कृपणस्य करावलम्बम् इदं शरीरं श्लथसन्धिजर्जरम् पतत्यवश्यं परिणामपेशलम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब आश्चर्यमेतद्धि मनुष्यलोके सुधां परित्यज्य विषं पिबन्ति नामानि नारायणगोचराणि त्यक्त्वान्यवाचः कुहकाः पठन्ति त्यजन्तु बान्धवाः सर्वे निन्दन्तु गुरवो जनाः तथापि परमानन्दो गोविन्दो मम जीवनम् सत्यं ब्रवीमि मनुजा स्वयमूर्ध्वबाहुर यो यो मुकुन्द नरसिंह जनार्दनेति जीवो जपत्यनुदिनं मरणे रणे वा पाषाणकाष्ठसदृशाय ददात्यभीष्टम् नारायणाय नम इत्यमुमेव मन्त्रम् संसारघोरविषनिर्हरणाय नित्यम् शृण्वन्तु भव्यमतयो यतयोऽनुरागाद् उच्चैस्तरामुपनिशाम्यहमूर्ध्वबाहुः चित्तं नैव निवर्तते क्षणमपि श्रीकृष्णपादाम्बुजान् निन्दन्तु प्रियबान्धवा गुरुजना गृह्णन्तु मुञ्चन्तु वा दुर्वादं परिघोषयन्तु मनुजा वंशे कलङ्कोऽस्तु वा तादृक्प्रेमधरानुरागमधुना मत्तायमानं तु मे कृष्णो रक्षतु नो जगत्त्रयगुरो कृष्णं नमध्वं सदा कृष्णेनाखिलशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति विश्वमेतदखिलं हे कृष्ण रक्षस्व माम्
हे गोपालक हे कृपा जलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्र करुणा पारीण हे माधव हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परं जानामि न त्वं विना दारावाराकरवरसुता ते तनूजो विरिञ्चिः स्तोता देवस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलम् तावकी देवकी ते माता मित्रं बलरिपुसुतस्तत्त्वदन्यं न जाने प्रणाममीशस्य शिरः फलं विदुः तदर्चनं पाणिफलं दिवौकसः मनः फलं तद्गुणतत्त्वचिन्तनम् वचः फलं तद्गुणकीर्तनं बुधाः श्रीमन्नाम प्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हा नः पूर्वं वाक्प्रवृत्ता न तस्मिन् स्तेन प्राप्तं गर्भवासादिदुःखम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां तु वैष्णवीम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णोः कृपां परमकारुणिकः खलु त्वम् संसारसागरनिमग्नमनन्तदीनम् उद्भर्तुमर्हसि हरे पुरुषोत्तमोऽसि क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगि भोगशयनीयशायिने माधवाय मधुविद्विषे नमः अलमलमलमेका प्राणिनां पातकानां निरसनविषये या कृष्णकृष्णेति वाणी यदि भवति मुकुन्दे भक्तिरानन्दसान्द्रा करतलकलिता सा मोक्षसाम्राज्यलक्ष्मीः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा रियं कृतिरियं कुलशेखरेण मुकुन्दमालां पठतां नराणाम् अशेषसौख्यं लभते न कस्वित् समस्तपापक्षयमेत्यदेहि प्रयाति विष्णोः परमं पदं तत् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।